वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः प्रथमं स्वागतं याहरामि। अहं SLP आञ्जनेय शर्मा। अद्य स्त्रीप्रत्यये चानुपसर्जने न इति परिभाषाम् अध्यापयामि। तत्र आदौ पाठस्य मुख्याः अंशाः। एकः अवतरणिका ग्रन्थविचारः, द्वितीयः परिभाषार्थः, तृतीयः परिभाषार्थस्य लक्ष्येषु समन्वयः, चतुर्थः श्यङः सम्प्रसारणम् इति सूत्रे भाष्ये वचनरूपेण पठिता एषा परिभाषा इति। प्रसंगात् अन्ये च केचन विषयाः अध्याप्यन्ते। तत्र प्रथमम् अवतरणिका ग्रन्थविचारः। स्त्रीप्रत्यये चानुपसर्जनेन इति परिभाषायाः अवतरणिका परिभाषेन्दुशेखरे एवमस्ति। नन्वेवं परमकारीशगन्धी पुत्रः इत्यत्रैव अतिकारीशगन्ध्या पुत्रः इत्यत्र श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति स्यात्। अत आह स्त्रीप्रत्यये चानुपसर्जनेन इति एवं अवतरणम् अस्ति। इदानीं ननु एवं इत्युक्ते प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा स्वीकारे परमकारीशगन्धी पुत्र इत्यत्रैव अतिकारीशगन्ध्या पुत्रः इत्यत्रापि सम्प्रसारणं प्राप्नोति इति तादृशशङ्का समाधानपरतया एषा परिभाषा अत्र अवतारिता इति अर्थः। परन्तु अस्मिन् अवतरणे परमकारीशगन्धी पुत्रः इत्यत्रैव इति दृष्टान्तः, अतिकारीशगन्ध्या पुत्रः इति तु दार्ष्टान्तिकः। परन्तु दृष्टान्तः अत्यन्तं प्रसिद्धः अबाधितः स्यात्, तदैव सः दृष्टान्तः भवितुमर्हति। परमकारीशगन्धी पुत्र इत्यत्रैव इत्युक्ते तत्र सम्प्रसारणस्य सिद्धिः बाधं विना सम्प्रसारणस्य सिद्धिर्भवति इति प्रतीयते। परन्तु एवं नास्ति, दृष्टान्तस्य सिद्धिः नास्ति। अतः एवं अवतरणं समीचीनं न भवति इति तदुपरि अवतारिका ग्रन्थोपरि शंका वर्तते। इदानीं तत्र दृष्टान्त असिद्धि निरूपणात् प्राक् पूर्वं परमकारीशगन्धी पुत्रः इति दृष्टान्तभूतस्य उदाहरणस्य सिद्धिः कथम्, अनन्तरम् अतिकारीशगन्ध्या पुत्रः इति दार्ष्टान्तिकस्य सिद्धिः कथं, सिद्धिः नाम निष्पत्तिः कथम् इति प्रथमतः अस्माभिः द्रष्टव्यं। तत्र पूर्वं परमकारीशगन्धी पुत्रः इत्यत्र प्रदर्श्यते करीशस्येव गन्धः यस्य सः, अथवा करीश इव गन्धः यस्य सः इति विग्रहे बहुव्रीहि समासे करीशगन्ध इति जाते उपमानाच्च इति सूत्रेण समासान्ते इकारीकृते करीशगन्धी इति शब्दः निष्पद्यते। अनन्तरं करीशगन्धेः अपत्यं स्त्री इत्यर्थे तस्यापत्यम् इति सूत्रेण अण्प्रत्यये करीशगन्धि शब्दे आद्यस्य अचः वृद्धौ तद्धितेषु जामादेः सूत्रेण वृद्धौ कारीशगन्धी अ इति स्थिते अत्र अणियोर् अनार्षयोर् गुरूपोत्तमयो श्यङ्गोत्रे इति सूत्रेण अण् प्रत्ययस्य स्थाने श्यङ् आदेशे य इति मात्रम् अवशिष्यते।
भसंज्ञायां यस्येति च इति सूत्रेण इकारस्य लोपे कारीषगन्धिया इति जाते अनन्तरं चाप् प्रत्यये यङश्चाप् इति सूत्रेण चाप् प्रत्यये कारीषगन्ध्या इति रूपं सिद्ध्यति। ततः परमाचासौ कारीषगन्ध्या च इति विग्रहे सन्महत् परमोत्तमोत्कृष्टाः पूज्यमानैः इति सूत्रेण कर्मधारये समासे कृते परमकारीषगन्ध्या इति शब्दः निष्पद्यते। अनन्तरं परमकारीषगन्ध्यायाः पुत्रः इति विग्रहे षष्ठी समासे परमकारीषगन्ध्या पुत्र इति स्थिते श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रेण यकारस्य संप्रसारणे इकारे संप्रसारणाच्च इति पूर्वरूपे संप्रसारणस्य इति इकारस्य दीर्घे परमकारीषगन्धी पुत्रः इति रूपेण भाव्यम् अथवा परमकारीषगन्धी पुत्रः इति रूपं भवति इति स्थितिः। एवं परमकारीषगन्धी पतिः इत्यत्रापि अत्र यथा संप्रसारणं तथा अतिकारीषगन्ध्या पुत्रः इत्यत्रापि संप्रसारणं प्राप्नोति इति अवतरणिका ग्रन्थस्य आशयः वर्णनीयः। परन्तु एवं कथनं नोपपद्यते दृष्टान्तस्य असिद्धत्वात्। दृष्टान्तस्य असिद्धत्व कथनात् प्राक् दार्ष्टान्तिकस्य अतिकारीषगन्ध्या पुत्रः इत्यस्यापि निष्पत्तिं पश्यामः। तत्रापि पूर्ववत् करीष इव गन्धः यस्य इति विग्रहे बहुव्रीहि समासे अनन्तरम् उपमानाच्च इति सूत्रेण समासान्ते इकारे करीषगन्धी इति जाते करीषगन्धेः अपत्यं स्त्री इति विग्रहे अण् प्रत्यये अणयोरनार्षयोर्गुरूपोत्तमयोष्यङ्गोत्रे इति सूत्रेण अणः स्थाने श्यङादेशे अनन्तरं चाप् प्रत्यये कारीषगन्ध्या इति जाते ततः ताम् अतिक्रान्ता इत्यर्थे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन समासे अतिकारीषगन्ध्या इति जाते अस्य पुत्रशब्देन सह समासे अर्थात अतिकारीषगन्ध्यायाः पुत्रः इति विग्रहे षष्ठी तत्पुरुष समासे अतिकारीषगन्ध्या पुत्रः इति सिद्ध्यति इति स्थितिः। एवं इदानीम् अवतरणग्रन्थस्य आशयः न समीचीनः इति वक्तव्यं खलु। तत्र परमकारीषगन्धी पुत्रः इति दृष्टान्तेपि कथं संप्रसारणं सिद्ध्यति इति शङ्का वर्तते। प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा स्वीकारे श्यङः संप्रसारणम् इति सूत्रस्य अर्थः कः इति अस्माभिः चिन्तनीयं। प्रथमतः तत्र श्यङः प्रत्ययतया प्रत्ययग्रहणपरिभाषया तदादि तदन्तांशयोः द्वयोरपि उपस्थितौ श्यङ् विधानावध्यादेः श्यङन्तस्य शब्दस्वरूपस्य संप्रसारणं भवति तत्पुरुषसमासे पुत्रपतिशब्दयोः उत्तरपदयोः परयोः इति सूत्रस्य अर्थः। अर्थात श्यङ् यस्माद्विहितः तदादि तदन्तं यत् पूर्वपदं तस्य संप्रसारणं स्यात् पुत्रपत्योः उत्तरपदयोः परयोः तत्पुरुषे इति अर्थः वक्तव्यः। तथा सति अत्र
परमकारीषगन्धी पुत्रः इति दृष्टान्ते श्यङ् यस्माद्विहितः करीषगन्धि शब्दात् श्यङ् विहितः तत् पूर्वपदं नास्ति यतोहि श्यङ् यस्माद्विहितः तदादि तदन्तं कारीषगन्ध्या इत्येव वर्तते तस्य च पूर्वपदत्वं नास्ति यच्च पूर्वपदं परमकारीषगन्ध्यायाः पुत्रः इति विग्रहे समासे तत्र पुत्र इति पति इति उत्तरपदं भवति पूर्वपदं तु परमकारीषगन्ध्या इति भवति परन्तु परमकारीषगन्ध्या इति श्यङन्त तदादि न भवति यतोहि परमकारीषगन्धि शब्दात् श्यङ् न विहितः अतः तस्य श्यङन्त तदादित्वं नास्ति परमकारीषगन्ध्या इत्यस्य श्यङन्त तदादित्वं नास्ति एवञ्च श्यङन्त तदादित्वं पूर्वपदत्वं च यदा नास्ति कथं तत्र सम्प्रसारणं भवति प्रत्ययग्रहण परिभाषायाः प्रत्ययग्रहणे यस्मात् सविहितः इत्यादि परिभाषायाः सत्वे परमकारीषगन्ध्या पुत्र इत्यत्र श्यङन्तस्य सम्प्रसारण प्रसक्तिरेव नास्ति अतः तत्र दृष्टान्ते सम्प्रसारणस्य अप्रसक्तेः कथं अयं दृष्टान्तः भवति दृष्टान्तस्य अभावे अयम् अवतारणिका ग्रन्थ एव असमीचीनः भवति इति शङ्का एतादृशशङ्कायाः समाधानाय केचन एवं कुर्वन्ति तत्र अवतरणिका ग्रन्थे इव अपि शब्दं भिन्नक्रमं कृत्वा अतिकारीषगन्ध्या पुत्र इत्यत्रेव परमकारीषगन्धी पुत्र इत्यत्रापि इति योजयन्ति इत्युक्ते एकत्र विद्यमानम् अपि शब्दम् अन्यत्र एकत्र विद्यमानम् इव शब्दम् अपरत्र च योजयन्ति तथा च परमकारीषगन्धी पुत्र इत्यत्रापि अतिकारीषगन्ध्या पुत्र इत्यत्रैव श्यङः सम्प्रसारणं पुत्रपत्योः इति स्यात् इति वाक्ययोजना सम्पत्स्यते एवञ्च मरुस्थल्यामिव उसीनरेपि वृष्टिः इति वाक्ये मरुस्थल्यामिव उसीनरेपि वृष्टिरूपकार्याभावः यथा प्रतीयते तथा इहापि अतिकारीषगन्ध्या पुत्र इत्यत्र यथा न सम्प्रसारणं तथा परमकारीषगन्धी पुत्र इत्यत्रापि सम्प्रसारणरूपकार्याभावापत्तिः परन्तु अत्र सम्प्रसारणकार्यम् इष्टम् इति सम्प्रसारण अभावापत्तिः इति तात्पर्यावगत्या अवतरणसङ्गतिम् अवस्थापयन्ति केचित् इदानीम् अतिकारीषगन्ध्या पुत्रः इत्यत्र सम्प्रसारण अभावः अस्माकं प्रसिद्ध एव कुतः अत्र पूर्वपदम् अतिकारीषगन्ध्या इति तस्य श्यङन्त तदादित्वं नास्ति यच्च श्यङन्त तदादि कारीषगन्ध्या इति तत्तु पूर्वपदं नास्ति अतिकारीषगन्ध्या पुत्र इत्यत्र अतः तत्र प्रत्ययग्रहणपरिभाषा सत्वे सम्प्रसारणप्रसक्तेः अभावात् यथा अभावः तथैव परमकारीषगन्धी पुत्र इत्यत्रापि सम्प्रसारणप्रसक्तेः अभावः प्राप्नोति इति एवं रीत्या अपि इव शब्दयोः भिन्नक्रमेण योजनां कृत्वा अवतरणिका ग्रन्थस्य आशयम् एवं वर्णयन्ति केचित्तु एतत् केचित्तु इत्युक्ते अन्ये केचित् एतत् क्लेशम् असहमानाः यथास्थितमेव अवतरणिका ग्रन्थं समीचीनं मत्वा एवं व्याचक्षते तत्र इवकार अपिकारयोः भिन्नक्रमता नापेक्षिता यथाश्रुतग्रन्थ एव साधुः इति तेषाम् आशयः
कथमिति चेत् श्यङः सम्प्रसारणम् इति सूत्रे श्यङः श्यङ् इति प्रत्ययः अनन्तरं तत्र तत्पुरुषे इत्यनेन पूर्वपदम् उत्तरपदञ्च आक्षिप्यते यतोहि तत्पुरुषसमासः समासः इत्युक्ते पूर्वपदम् उत्तरपदञ्च विना न सम्भवति इति तत्पुरुषेण पूर्वपद उत्तरपदयोः आक्षेपः भवति अतश्च अत्र पूर्वपदं वर्तते श्यङः इति पूर्वपदस्य विशेषणं तथा च श्यङन्तं पूर्वपदम् इति लभ्यते परन्तु न केवलम् एकः तदन्तविधिः तत्र वनोरच इत्यादौ तदन्तविधिद्वयसिद्ध्यर्थम् एवं वदन्ति क्वचित् उपात्तविशेष्यसत्त्वेपि शब्दस्वरूपं विशेष्यमादाय तदन्तविधिः कर्तव्यः तेन वनोरच इत्यत्र प्रातिपदिकादिति विशेष्यस्य सत्त्वेपि शब्दस्वरूपम् अध्याहृत्य वन इति शब्दस्वरूपस्य विशेषणं कृत्वा वन्नन्तं यत् तदादि शब्दस्वरूपम् एतत् पुनः प्रातिपदिकादित्यस्य विशेषणं क्रियते चेत् द्वितीय तदन्तविधिरपि प्राप्नोति तथा च वन्नन्तं यत् तदादि शब्दस्वरूपं तदन्तं यत् प्रातिपदिकं तस्मात् ङि प्रत्ययः स्यात् नस्य रेफादेशश्च इत्यर्थः स्वीकृतः तेनैव अतिधीवरी इत्यादि स्थले ङि रेफादेशौ सिद्ध्यतः इत्युक्तम् ततश्च कः आशयः क्वचित् उपात्तविशेष्यसत्त्वेपि शब्दस्वरूपं विशेष्यमध्याहृत्य तद्विशेष्यक तदन्तविधिः अनन्तरञ्च उपात्तविशेष्यम् आदाय अन्यः तदन्तविधिः इति तदन्तविधिद्वयं स्वीक्रियते इति प्रक्रिया अस्माभिः अन्यत्र दृष्टा तद्वदेव अत्रापि पूर्वपदम् इति सन्निहितस्य विशेष्यस्य सत्त्वेपि शब्दस्वरूपं विशेष्यमध्याहृत्य प्रथमतः एकः तदन्तविधिः श्यङन्तं यत् तदादि शब्दस्वरूपम् अनन्तरं पूर्वपदविशेष्यकतया अन्यः तदन्तविधिः तथा च श्यङन्तं यत् तदादि शब्दस्वरूपं तदन्तं यत् पूर्वपदं तस्य सम्प्रसारणं स्यात् पुत्रपत्योः उत्तरपदयोः इत्यर्थः तत्र स्वीक्रियते तथा सति इदानीं श्यङन्तं यत् तदादि शब्दस्वरूपम् इत्युक्ते प्रकृत उदाहरणे परमकारीषगन्धी इत्यत्र श्यङन्तं यत् तदादि पूर्वपदं कारीषगन्ध्या इति तदन्तं यत् पूर्वपदम् इत्युक्ते परमकारीषगन्ध्या इति अतः तस्य श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रेण सम्प्रसारणं बाधं विना सिद्ध्यति तथा च श्यङः सम्प्रसारणम् इति सूत्रे तदन्तविधिद्वयस्वीकारेण परमकारीषगन्धीपुत्र इत्यत्र यथा सम्प्रसारणं सिद्धं तद्वत् अतिकारीषगन्ध्या पुत्रः इत्यत्रापि श्यङन्तं यत् तदादि तदन्तं यत् पूर्वपदम् इत्युक्ते अतिकारीषगन्ध्या भवतीति कृत्वा तस्य पुत्रपति रूप उत्तरपदं परतया अस्तीति कृत्वा तत्रापि सम्प्रसारणं प्राप्नोति परन्तु तन्नेष्टं कथं तस्य वारणम् इति अवतरणिका ग्रन्थस्य आशयः यथाश्रुतग्रन्थ एव समीचीनः इति तेषाम् अभिप्रायः परन्तु यथा कथञ्चिद्वा भवतु परन्तु अत्र अतिकारीषगन्ध्या पुत्र इत्यत्रैव परमकारीषगन्ध्या पुत्रः इत्यत्र दोषः भवति इति वा कथ्यतां परमकारीषगन्धीपुत्र इत्यत्र यथा सम्प्रसारणं प्राप्तं तद्वत् अधिकारीषगन्ध्या पुत्र इत्यत्रापि इत्युक्ते अनिष्टस्थलेपि प्राप्नोति इति वा उच्यतां सर्वदापि दोषः अस्ति प्रत्ययग्रहणपरिभाषा स्वीकारे
एवं दोषः अस्ति संप्रसारणं भवति चेत् उभयत्रापि भवति न भवति चेत् उभयत्रापि न भवति अस्माकम् इष्टं तु परमकारीशगन्धीपुत्रः इत्यत्र संप्रसारणम् इष्टम् अतिकारीशगन्ध्यापुत्रः इति नेष्टम् इयं व्यवस्था कथं सिद्ध्यति इति शंका तादृश शंका समाधानपरतया इयं परिभाषा अवतारिता परिभाषेन्दुशेखरे स्त्री प्रत्यये च अनुपसर्जनेन इति तत्र अनुपसर्जनेन इति परिभाषा सामान्यतः एतत् परिभाषा दर्शने अस्माकम् एवं भवति अनुपसर्जने स्त्री प्रत्यये तदादिविधिः न भवति इति सामान्यतः अर्थः प्रतीयते परन्तु तथा वक्तुं न शक्यते यतोहि उपसर्जन स्त्री प्रत्ययः वा अनुपसर्जन स्त्री प्रत्ययो वा कस्मिन्नपि सूत्रे न भवति सूत्रे अत्र सूत्रे स्त्री प्रत्ययः उपसर्जन स्त्री प्रत्ययः अस्मिन् सूत्रे अनुपसर्जन स्त्री प्रत्ययः इति न भवति परन्तु लक्ष्ये एव भवति उपसर्जनं वा उपसर्जन स्त्री प्रत्ययो वा अनुपसर्जन स्त्री प्रत्ययो वा लक्ष्ये भवति यथा परमकारीश गन्धीपुत्रः इत्यत्र स्त्री प्रत्ययः अनुपसर्जन स्त्री प्रत्ययः अतिकारीशगन्ध्यापुत्रः इत्यत्र उपसर्जन स्त्री प्रत्ययः अतश्च उपसर्जने अनुपसर्जने स्त्री प्रत्यये तदादिविधिः न इति परिभाषार्थः तथा वक्तुं न शक्यते किन्तु अनुपसर्जन स्त्री प्रत्ययस्य लक्ष्ये सत्वेपि तत्र तदादिविधेर प्राप्तेः प्रत्ययग्रहणे यस्मात् स इति परिभाषायाः अपवादभूतत्वात् अस्यां परिभाषायामपि ग्रहणपदं योजनीयं तथा च यत्र शास्त्रे लक्ष्यगत अनुपसर्जन स्त्री प्रत्ययबोधकं पदं गृहीतं लक्ष्यगत अनुपसर्जन स्त्री प्रत्ययबोधकं पदं गृहीतं तत्र तदादिनियमो न इत्यर्थः स्वीकार्यः इत्थं यत्र शास्त्रे स्त्री प्रत्ययग्रहणम् अस्ति तत्र शास्त्रस्य आवृत्या द्वौ वाक्यार्थौ कर्तव्यौ तदादिविधि घटितः एकः तद्रहितश्च अपरः अर्थात एवमायाति स्त्री प्रत्यय घटितं सूत्रं तु एकमेव लक्ष्याणि तावत् भिन्नानि वर्तन्ते क्वचित् उपसर्जन स्त्री प्रत्यय घटितानि कानिचित् उदाहरणानि अथवा कानिचित् लक्ष्याणि अनुपसर्जन स्त्री प्रत्यय घटितानि अन्यानि लक्ष्यानि तथा च एवं भिन्न लक्ष्य विषयकतया तत्सूत्रम् आवर्तनीयम् आवृत्ते उपसर्जन स्त्री प्रत्यय विषयकतया आवृत्ते सूत्रे अर्थः कयाचिद्रीत्या वक्तव्यः अनुपसर्जन स्त्री प्रत्यय विषयकतया आवृत्ते सूत्रे अन्यया रीत्या वक्तव्यः कुत्र तदादिपद घटितः वाक्यार्थः करणीयः कुत्र च तदादिपद रहितः इति जिज्ञासायां एषा परिभाषा व्यवस्थायै समुपादेया भवति अत्र इदमपि द्रष्टव्यं स्त्री प्रत्यये च अनुपसर्जनेन इत्येव पदानि सन्ति तत्र तदादिविधिः इति कथम् आगतं पदम् अकस्मात् पूर्वोत्तर परिभाषयोः यद्यपि पूर्वपरिभाषायां तदादिपदम् अस्ति परन्तु अत्र कथम् अकस्मात् आगतम् इति चेत् शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति भाष्ये तत्र क्रमः एवं वर्तते तत्परिशीलने अस्माकम् अत्र तदादिविधिः इति पदम् अत्र योजनीयम् इति अस्माकं ज्ञायते एतच्च अनन्तरं स्फुटं भवति अस्य भाष्यारूढत्व प्रतिपादनकाले अयम् अंशः
स्फुटो भवति। यः स्त्री प्रत्ययः स्त्रियं प्राधान्येन आह तत्र तदादि नियमो न। यस्तु अप्राधान्येन आह, यस्तु इत्युक्ते यस्तु स्त्री प्रत्ययः अप्राधान्येन आह तत्र तदादि नियमः अस्त्येव इति सामान्यतः अर्थः। यत्र लक्ष्ये स्त्री प्रत्ययः स्त्रियं प्राधान्येन आचष्टे तादृशे लक्ष्ये संगमनाय प्रवृत्ते शास्त्रे तदादि नियमो न। तेन परमकारीषगन्धी पुत्रः इत्यत्र कर्मधारय समासे उत्तरपदार्थस्य प्राधान्यात् स्त्री प्रत्ययार्थस्य च मुख्यत्वात् इत्युक्ते उपसर्जनत्वं नास्ति, मुख्यत्वात् स्त्री प्रत्ययः स्त्रियं प्राधान्येन आचष्टे। अतः तदादिनियमरहितवाक्यार्थेन श्यङन्तस्य पूर्वपदस्य संप्रसारणं स्यात् पुत्रपत्योः तत्पुरुषे इत्येवं विधेन संप्रसारणं जायते। इत्युक्ते इदानीं परमकारीषगन्धी पुत्रः इत्येतत् विषयकतया प्रवृत्ते शङसंप्रसारणम् इति सूत्रे तदादि नियमः नास्ति, किन्तु केवलं तदन्तांश एव भवति, न च श्यङन्तं यत् पूर्वपदम् इत्येव तत्र अर्थः। इदानीं श्यङन्तत्वं परमकारीषगन्ध्या इत्यस्यापि अस्ति। श्यङन्तं यत् तदादि इत्युक्ते परमकारीषगन्ध्या न भवति, परन्तु केवलं श्यङन्तम् इत्युक्ते तु परमकारीषगन्ध्या इति भवत्येव। अतः तत्र संप्रसारणं भवति। अतिकारीषगन्ध्या पुत्रः इत्यत्र करीषगन्धेः अपत्यं स्त्री इत्यर्थे जातस्य श्यङ प्रत्ययार्थस्त्रीत्वस्य अतिक्रान्तार्थं प्रति उपसर्जनत्वम् अस्ति। स्त्रीत्वं श्यङ प्रत्ययार्थस्त्रीत्वम् अतिक्रान्तार्थं प्रति विशेषणम् उपसर्जनं भवति। अतएव अत्यादय इति समासार्थं प्रति उपसर्जनं भवति इत्यपि वक्तुं शक्यते। तथा च स्त्री प्रत्ययः न स्त्रियं प्राधान्येन आचष्टे, कुत्र अतिकारीषगन्ध्या इत्यत्र। अतः उपसर्जनत्वात् तदादिनियमघटितवाक्यार्थेन श्यङन्त तदादि पूर्वपदस्य संप्रसारणं स्यात् पुत्रपत्योः उत्तरपदयोः परयोः तत्पुरुषे इत्यर्थे श्यङ प्रत्ययः यस्मात् करीषगन्धेः विहितः तदादि तदन्तं पदं कारीषगन्ध्या इति तच्च तत्पुरुषसमासस्य पूर्वपदं नास्ति। यच्च पूर्वपदम् अतिकारीषगन्ध्या इति पूर्वपदं तत् श्यङन्त तदादि नास्ति इति स्पष्टमेव खलु इति। अतः अतिकारीषगन्ध्या इत्यत्र संप्रसारणाभावः सिद्ध्यति। इत्थं यत्र लक्ष्ये अनुपसर्जन स्त्री प्रत्ययः तमादाय प्रवर्तमाने सूत्रे तदादि नियमो न तत्र तदादिना अतदादेः व्यावृत्तिः न भवति। अतदादौ तदादित्वम् आरोप्यते इति केचन सरलतया अर्थबोधाय एवं वदन्ति। तत्र परमकारीषगन्ध्या इत्यस्मिन् विद्यमानं श्यङन्त तदादित्वं परमकारीषगन्ध्या इत्यस्मिन्नपि आरोप्यते, परन्तु अतिकारीषगन्ध्या इत्यत्र एतत्स्थले तु न भवति, एवम् आरोपो न भवति इति वदन्ति। केचित्तु पूर्वोक्तं वाक्यार्थद्वयं न कल्पयन्ति, किन्तु परिभाषार्थम् इत्थं कुर्वन्ति। यत्र लक्ष्ये अनुपसर्जन स्त्री प्रत्ययः तमादाय प्रवृत्तिका सूत्रं शास्त्रं तु एकमेव शास्त्रं लक्ष्यद्वये प्रवर्तते, तत्र आवृत्तिः नास्ति इति तेषाम् अभिप्रायः।
अतश्च यत्र लक्ष्ये अनुपसर्जन स्त्री प्रत्ययः तमादाय प्रवृत्ति काले शास्त्रे तदादि नियमो न भवति किन्तु तदेव शास्त्रं यदा यत्र लक्ष्ये उपसर्जन स्त्री प्रत्ययः तत्र तादृशं स्त्री प्रत्ययं लक्ष्यीकृत्य प्रवर्तते तदा तदादि नियमः भवति इति। एवं अनुपसर्जन स्त्री प्रत्यय विषय वाक्ये तदादि विधिर्न उपसर्जन स्त्री प्रत्यय विषय वाक्ये तदादि विधिः भवत्येव इति अर्थः स्वीकार्यः। तत्र आवृत्तिं कृत्वा वा आवृत्तिम् अकृत्वा वा कथंचित् सूत्रस्य अर्थः एवं वर्णनीयः। वर्णिते तु परमकारीषगन्धी पुत्रः इत्यत्र संप्रसारणं भवति, अतिकारीषगन्ध्या पुत्र इत्यत्र संप्रसारणं न भवति, एवं इष्टसिद्धिर्भवति इति प्रघट्टकस्यास्य अर्थः। तदेतदुक्तं मूले स्त्री प्रत्यये इति विषय सप्तमी। यः स्त्री प्रत्ययः स्त्रियं प्राधान्येन आह तत्र तदादि नियमो न, यस्तु अप्राधान्येन आह तत्र तदादि नियमः अस्त्येव इत्यर्थः इति। इदं पूर्वोक्तम् अर्थं मनसि निधाय परिभाषेन्दुशेखरग्रन्थे इयं पङ्क्तिः लिखिता। अत्र काचन शङ्का जायते। अतिराजकुमारिः इत्यत्र गोस्त्रियोरुपसर्जनस्य इति सूत्रेण ह्रस्वः न स्यात् इति। तथा हि तत्र प्रथमतः कुमारशब्दात् वयसि प्रथमे सूत्रेण ङी प्रत्ययः कुमारी इति भवति। राज्ञः कुमारी राजकुमारी, अतिक्रान्तः राजकुमारीम् इत्यर्थे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति सूत्रेण समासे अतिराजकुमारी इत्यत्र इदानीं राजकुमारी इति स्त्रीप्रत्ययान्तम् उत्तरपदम् उपसर्जनम् अतिक्रान्तार्थं प्रति उपसर्जनं वर्तते इति कृत्वा गोस्त्रियोरुपसर्जनस्य इति सूत्रेण ह्रस्वे राजकुमारिः इति रूपम् इष्टम् अस्माकम्। परन्तु अतिराजकुमारिः इत्यत्र गोस्त्रियोरुपसर्जनस्य इति सूत्रेण ह्रस्वः न प्राप्नोति इति। कुतः इत्युक्ते प्रथमतः सूत्रस्य उपसर्जनं यो गोशब्दः स्त्रीप्रत्ययान्तं च उत्तरपदं तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् इति। इदानीं अतिराजकुमारिः इत्यत्र राजकुमारीम् अतिक्रान्तः इत्यत्र स्त्रीप्रत्ययान्तत्वं कस्य सम्पादनीयं? राजकुमारी इत्यस्य स्त्रीप्रत्ययान्तत्वं सम्पादनीयम्। इदानीं राजकुमारी इति स्त्रीप्रत्ययान्तम् अतिक्रान्तार्थं प्रति उपसर्जनं वर्तते। अतः इदानीं वस्तुतः स्त्रीप्रत्ययान्तत्वं कुत्र वर्तते? स्त्रीप्रत्ययान्तत्वं नाम स्त्रीप्रत्ययान्त तदादि, यस्मात् स्त्रीप्रत्ययो विहितः तदादि स्त्रीप्रत्ययान्तं शब्दस्वरूपम् इति खलु अर्थः। तत्र तादृशं शब्दस्वरूपम् अत्र कुमारी इति भवति। यतः कुमारशब्दादेव ङी प्रत्ययो जातः। अतः स्त्रीप्रत्ययान्त तदादि इत्युक्ते कुमारी इति भवति। परन्तु राजकुमारी इति तु न भवति, यतोहि राजकुमारशब्दात् ङीप् न विहितः। अतः तत्र स्त्रीप्रत्ययान्तत्वं प्रकृतपरिभाषया आनेयम्। स्त्रीप्रत्यये च अनुपसर्जनेन इति परिभाषया तदादि नियमो नास्ति इति उक्त्वा तदादि नियमो नास्ति इति कृत्वा राजकुमारी इत्यस्यापि स्त्रीप्रत्ययान्तत्वं भवति इति अस्माभिर्वक्तव्यं। परन्तु एषा परिभाषा कुत्र प्रवर्तते? अनुपसर्जन स्त्रीप्रत्ययस्थले एव प्रवर्तते।
परन्तु अतिराजकुमारी इत्यत्र राजकुमारी इति स्त्रीप्रत्ययान्तम् अतिक्रान्तार्थं प्रति उपसर्जनं वर्तते खलु। तथा च उपसर्जनत्वात् तदादि नियमे सति इदानीं स्त्रीप्रत्ययान्तं न भवति। राजकुमारी इति स्त्रीप्रत्ययान्तं न भवति। अतः तस्य उपसर्जनत्वेपि स्त्रीप्रत्ययान्तत्व अभावात् ह्रस्वः न भवति, ह्रस्वः न प्राप्नोति। तत्र कुमारी इत्येव स्त्रीप्रत्ययान्त तदादि, राजकुमारी इति तु न। अतः तस्य अतिक्रान्तार्थं प्रति उपसर्जनत्वं कस्य वर्तते? राजकुमारी इत्यस्य वर्तते। तस्य स्त्रीप्रत्ययान्तत्वं नास्ति। अतः गोस्त्रियोरुपसर्जनस्य इत्यनेन न प्राप्नोति इति शङ्का। तत्र समाधानम् एवं वक्तव्यं, यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वं प्रकृतपरिभाषया आनेयं तदर्थनिरूपितम् अनुपसर्जनत्वं यत्र तत्र इयं परिभाषा प्रवर्तते इति अर्थः वक्तव्यः। प्रत्यासत्य यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वम् आनेयं प्रकृतपरिभाषया तदर्थनिरूपितम् अनुपसर्जनत्वं यत्र तत्रैव इयं परिभाषा प्रवर्तते। अत्र अतिराजकुमारिः इत्यत्र प्रकृते स्त्रीप्रत्ययान्तत्वं राजकुमारी इत्यस्य आनेयं, परन्तु अत्यर्थनिरूपितम् उपसर्जनत्वं वर्तते। अपि च एकविभक्ति च पूर्वनिपाते इति सूत्रेण विहितं यत् उपसर्जनत्वं तदपि तत्र वर्तते। एकविभक्ति च पूर्वनिपाते इति सूत्रेण विग्रहे यन्नेतविभक्तिकं शब्दस्वरूपं तत् उपसर्जनसंज्ञं स्यात्। इदानीं राजकुमारीम् अतिक्रान्तः, राजकुमारीम् अतिक्रान्तं, राजकुमारीम् अतिक्रान्तेन, राजकुमारीम् अतिक्रान्ताय इत्यादि विग्रहेषु राजकुमारीम् इति नियतविभक्तिकं पदं, विग्रहे नियतविभक्तिकं पदम् उपसर्जनसंज्ञं भवति। तथा च तत्र उपसर्जनत्वं एवं रूपम् उपसर्जनत्वमप्यस्ति। अर्थात् एवं ज्ञातव्यम्, उपसर्जनत्वं द्विविधं, लौकिकम् उपसर्जनत्वम्, अन्यनिष्ठविशेष्यतानुरूपित प्रकारताश्रयत्वम् अथवा अन्यं प्रति विशेषणत्वम् एकम् उपसर्जनत्वं, शास्त्रीयम् उपसर्जनत्वम् एकविभक्ति च पूर्वनिपाते इत्यादि सूत्रेण कृतम् उपसर्जनत्वं। प्रकृते उभयमपि अस्ति। अतः स्त्रीप्रत्यये चानुपसर्जनेन इत्यनेन तदादि नियमात् स्त्रीप्रत्ययान्तत्वं तस्य न स्यात्, तस्य कस्य राजकुमारी इत्यस्य न स्यात्। परन्तु उपर्युक्त प्रत्यासत्य अत्र यन्निरूपितम् उपसर्जनत्वं तावतः स्त्रीप्रत्ययान्तत्वेन आवश्यकम्। इदानीं यन्निरूपितम् उपसर्जनत्वं यावतः स्त्रीप्रत्ययान्तत्वं तावतः स्त्रीप्रत्ययान्तत्वम् आवश्यकम्। इदानीम् उपसर्जनत्वं तु राजकुमारी इत्यस्य उपसर्जनत्वम् अस्ति। शास्त्रीयम् उपसर्जनत्वं वा लौकिकम् उपसर्जनत्वं वा अतिक्रान्तार्थं प्रति विशेषणत्वरूप उपसर्जनत्वं वा राजकुमारी इत्यस्य अस्ति। तस्य स्त्रीप्रत्ययान्तत्वं नास्ति, तस्य स्त्रीप्रत्ययान्तत्वं नास्ति। अतः यावतः स्त्रीप्रत्ययान्तत्वम् आनेयं तावतः तदर्थं प्रति अनुपसर्जनत्वं वर्तते। यावतः स्त्रीप्रत्ययान्तत्वम् आनेयं तावतः तदर्थं प्रति अनुपसर्जनत्वात् तदादिनियमाभावेन राजकुमारी इत्यस्य स्त्रीप्रत्ययान्तत्वात् गोस्त्रियोरित्यनेन ह्रस्वः सिद्ध्यति। इत्युक्ते तत्र
इदानीं यावतः स्त्री प्रत्ययान्तत्वम् आनेयं राजकुमारी इत्यस्य स्त्री प्रत्ययान्तत्वम् आनेयं तावतः तदर्थं प्रति अनुपसर्जनत्वं राजकुमारी शब्दार्थं प्रति तस्य उपसर्जनत्वं नास्ति, तस्य स्त्री प्रत्ययार्थस्य उपसर्जनत्वं नास्ति, अनुपसर्जनत्वमेव वर्तते। अतः तत्र तदादि नियमाभावेन राजकुमारी इत्यस्य स्त्री प्रत्ययान्तत्वं भवति। उपसर्जनं यो गोशब्दः स्त्री प्रत्ययान्तञ्च उत्तरपदं तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् इत्यर्थकेन गोस्त्रियोरुपसर्जनस्य इति सूत्रेण ह्रस्वः सिद्ध्यत्येव। इत्युक्ते अतिराजकुमारिः इत्यत्र यस्य स्त्री प्रत्ययान्तत्वम् आनेयं तस्य तदर्थं प्रति उपसर्जनत्वं न स्यात्। यदि न भवति तदा स्त्री प्रत्ययान्तत्वं भवत्येव। प्रकृते राजकुमारी इत्यस्य स्त्री प्रत्ययान्तत्वम् आनेयं तदर्थं प्रति स्त्री प्रत्ययार्थस्य उपसर्जनत्वं नास्ति। तत्र प्रधानतया एव वर्तते स्त्री प्रत्ययः स्त्रियं प्राधान्येनैव बोधयति षष्ठी तत्पुरुषत्वात्। अतः तत्र स्त्री प्रत्यये च अनुपसर्जनेन इति निषेधो न भवति, तदादि नियमः तत्र न भवति। अतः केवलं स्त्री प्रत्ययान्तम् इत्येव अर्थः। अतश्च स्त्री प्रत्ययान्तत्वं राजकुमारी इत्यस्मिन् समुदायेपि अस्ति इति कृत्वा तत्र गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः सिद्ध्यति। अयमेव अंशः प्रत्यासत्या यस्य समुदायस्य स्त्री प्रत्ययान्तत्वम् आनेयं तदर्थं प्रति अनुपसर्जनत्वमेव एतत् परिभाषा प्रवृत्तौ निमित्तम्। तेन अतिराजकुमारिः इत्यादौ राजकुमारी शब्दार्थस्य अतिशब्दार्थं प्रति उपसर्जनत्वात् तदादि नियम अभावेन ह्रस्वसिद्धिः। अतएव अत्र परिभाषायां न शास्त्रीयम् उपसर्जनत्वम् असंभवात् इति मूले अयमेव अंशः मूले प्रतिपादितः। तत्र प्रत्यासत्या एव अर्थस्वीकार्यः इत्युक्तं। यदा प्रत्यासत्या एतादृश अर्थः स्वीक्रियते तत्र उपसर्जनत्वं यः स्त्री प्रत्ययः स्त्रियं प्राधान्येन आह इत्यादि रूपेण खलु अस्माभिः अर्थः उक्तः। इदानीं स्त्री प्रत्ययस्य स्त्री प्रत्ययार्थस्य उपसर्जनत्वं नाम एतादृश लौकिकोपसर्जनत्वमेव संभवति। कदापि विग्रहे नियतविभक्तिकत्वम् इत्यादि रूपं शास्त्रीयोपसर्जनत्वं कदापि न संभवति। यतोहि स्त्री प्रत्ययात् कदाचित् विभक्तिः नियतविभक्तिर्वा अनियतविभक्तिर्वा कदापि नोत्पद्यते। अतः अत्र परिभाषायां न शास्त्रीयम् उपसर्जनत्वम् असंभवात् इति मूले उक्तम्। अस्यां परिभाषायाम् अनुपसर्जनत्वं कीदृशं विवक्षितं लौकिकं वा शास्त्रीयं वा इत्युक्ते तत्र शास्त्रीयम् उपसर्जनत्वं न संभवति। कुतः? सर्वथा असंभवात्। विग्रहे यन् एतविभक्तिकं तदुपसर्जनसंज्ञं स्यादिति तदर्थः। परन्तु नियतविभक्तिकत्वं प्रातिपदिकस्य प्रत्ययान्तस्य वा संभवति न तु केवलप्रत्ययस्य। तथा च स्त्री प्रत्ययस्य उपसर्जनत्वम् अशक्यं। कीदृश शास्त्रीय उपसर्जनत्वम् अशक्यम्। अतः लौकिकमेव अत्र उपसर्जनत्वं ग्राह्यम् इति ग्रन्थकारस्य अभिप्रायः। तत्र अन्या शंका वर्तते। भवद्भिः गोस्त्रियोरुपसर्जनस्य इत्यत्र स्त्रीशब्देन स्त्री प्रत्ययान्तस्य इति अर्थः उच्यते। तत् कथं स्त्रीशब्दस्य ह्रस्वः स्यात् इत्येव अर्थः वक्तव्यः खलु इत्युक्ते तथा नास्ति। तत्र भाष्यकारादिभिः तत्र स्वरितत्वप्रतिज्ञाबलात् स्त्रीशब्देन स्त्री प्रत्ययान्तः शब्द एव अत्र स्वीकर्तव्यः इति
भाष्यादिषु वर्तते तदनुसारेण अत्र स्त्री शब्देन स्त्री प्रत्ययान्त शब्दस्यैव ग्रहणं न तु स्त्री शब्दमात्रस्य इति तस्याः अर्थः। अतः पूर्वोक्त विषयः सर्वोपि संगत एव। अत्र शास्त्रीयोपसर्जनत्वं न संभवति, लौकिकोपसर्जनत्वमेव संभवति। तत्रापि प्रत्यासक्तिः स्वीकार्या इति उच्यते। तत्र कैश्चित् व्याख्यातृभिः एवम् उच्यते, यथा माता पूज्या इत्युक्तौ सम्बन्धिशब्दत्वात् केन इत्याकाङ्क्षायां पुत्रेण इति फलति, तथा फलति। तथापि कस्याश्चित् पुत्रेण कस्यचित् माता पूज्या इत्यप्यर्थः स्यात्। तथा च स्वसुतस्य माता स्वभार्यापि पत्युः पूज्या स्यात्। अतः नियताकाङ्क्षयैव स्त्रीप्रत्यये चानुपसर्जनेन यस्याः पुत्रः तेन पुत्रेण स्वस्य माता पूज्या इति तत्र काचन प्रत्यासक्तिः स्वीक्रियते। एवमेव अत्रापि स्त्रीप्रत्यये चानुपसर्जनेन इत्यत्र किन्निरूपितम् अनुपसर्जनत्वम् इत्याकाङ्क्षा भवति, तदा यन्निरूपितं स्त्रीप्रत्ययान्तत्वं तन्निरूपितमेव अनुपसर्जनत्वम् इति प्रत्यासक्तिः स्फुरति। अत्र परिभाषायां न शास्त्रीयम् उपसर्जनत्वम् असम्भवात्। अतएव राजकुमारिः इत्यत्र ह्रस्वसिद्धिः कुतः अतिराज अत्र यन्निरूपितं स्त्रीप्रत्ययान्तत्वं राजकुमारी शब्दस्य स्त्रीप्रत्ययान्तत्वं तदर्थनिरूपितम् अनुपसर्जनत्वमेव राजकुमारी शब्दस्य अपेक्षितं, तदत्र वर्तते इति कृत्वा ह्रस्वसिद्धिः इति तेषां व्याख्यातॄणाम् अभिप्रायः। अनन्तरं एषा परिभाषा स्त्रीप्रत्ययग्रहणे न प्रवर्तते इति एकः अंशः। तत्र इयं परिभाषा प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाः अपवादभूता इति पूर्वमेव अस्माभिः ज्ञातं खलु। सा परिभाषा कुत्र प्रवर्तते? केवलं प्रत्ययग्रहणे एव तत् प्रवर्तते। सामान्यरूपेण वा विशेषरूपेण वा यत्र प्रत्ययस्य ग्रहणं तत्र सा परिभाषा प्रवर्तते। तदपवादभूतत्वात् एषा परिभाषापि उत्सर्गसमानदेशाः अपवादाः इति न्यायेन सामान्यरूपेण वा विशेषरूपेण वा स्त्रीप्रत्ययस्य ग्रहणं यत्र तत्रैव एषा परिभाषा प्रवर्तते, न तु स्त्रीप्रत्ययग्रहणे इति अर्थः अवश्यं स्वीकार्यः। यत्र प्रत्ययः स्त्रीप्रत्ययः संभवति अस्त्रीप्रत्ययोऽपि संभवति तत्र इयं परिभाषा न प्रवर्तते इति अर्थवत्सूत्रभाष्ये ध्वनितं। वस्तुतः इदानीं कुत्र इत्युक्ते गोस्त्र्योरुपसर्जनस्य इति सूत्रे स्त्रीप्रत्ययः सामान्यरूपेण गृहीतः स्त्रीपदेन। क्वचित् टाप् ङीप् इत्यादि रूपेण विशेषरूपेण स्त्रीप्रत्ययः कदाचित् गृह्यते, तत्र विशेषरूपेण स्त्रीप्रत्ययस्य ग्रहणम् इति अस्माभिः स्वीकर्तव्यं। तत्र स्त्रीप्रत्ययग्रहणम् इत्युक्ते यत्र प्रत्ययः इति केवलं प्रत्ययम् उद्दिश्य किमपि कार्यं विधीयते चेत् तत्र प्रत्ययपदेन कदाचित् स्त्रीप्रत्ययः ग्रहीतुं शक्यते, अस्त्रीप्रत्ययोपि ग्रहीतुं शक्यते। तादृशस्थले स्त्रीप्रत्ययघटित लक्ष्ये संगमनाय प्रवृत्ते शास्त्रे एषा परिभाषा न प्रवर्तते। इदानीं श्यङः सम्प्रसारणं पुत्रपत्योः इति सूत्रे श्यङ् इति स्त्रीप्रत्ययः विशेषरूपेण गृहीतः। अतः तत्र यथा
प्रवर्तते स्त्री प्रत्यये चानुपसर्जनेन इति परिभाषा तथा स्त्री प्रत्यय योः उभयोः स्त्री प्रत्ययोरुभयोरपि प्रत्ययपदेन ग्रहणं यत्र वर्तते तत्र एषा परिभाषा न प्रवर्तते। अयम् अंशः कृतद्धितसूत्रे अर्थवत्सूत्र भाष्ये च ध्वनितः। तत्र भाष्ये कृतद्धित समासाश्च इति सूत्रे समासग्रहणं नियमार्थम् इत्युक्तं, परन्तु नियमार्थं किमर्थं नियमार्थम् इति समासस्य राजन्यस्पुरुषासु इत्यादि समासस्थले प्रत्ययान्तत्वं नाम तदादित्वं नास्ति इति कृत्वा अप्रत्यय इति निषेध अभावात् अर्धवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेनैव प्रातिपदिकसंज्ञा सिद्ध्यति इति कृत्वा तदर्थं समासग्रहणं नावश्यकं, समासग्रहणं क्रियमाणं सिद्धे सत्यारभ्यमाणो विधिर्नियमाय कल्पते इति न्यायेन नियमार्थं भवति इत्युक्तं। परन्तु इदानीं राजकुमारी इति समुदायस्य प्रत्ययान्तत्वेन अप्रत्ययः इति इदानीं निषेधात् न प्रातिपदिकसंज्ञा इति समासग्रहणं विध्यर्थं स्यात्। यदि स्त्री प्रत्ययोः उभयोः प्रत्ययपदेन ग्रहणं तत्र इयं परिभाषा स्यात् तदा अर्थवधातुरप्रत्ययः इत्यत्र प्रत्ययपदेन स्त्री प्रत्ययस्यापि ग्रहणे तत्रापि अनुपसर्जन स्त्री प्रत्ययस्थले तदादिनियमाभावात् राजकुमारी इत्यस्य प्रत्ययान्तत्वं वर्तते इति कृत्वा अप्रत्ययः इति निषेधे प्राप्ते तत्र तादृशसमासे प्रातिपदिकसंज्ञा विध्यर्थं समासग्रहणं चरितार्थं वर्तते इति कृत्वा समासग्रहणस्य नियमार्थत्वोक्तिः असंगता स्यात्। तादृश स्थितिः तथा भाष्यकारेण नियमार्थत्व कथनं किं सूचयति इत्युक्ते प्रत्ययाप्रत्ययग्रहणे इयं परिभाषा न प्रवर्तते इति सूचयति। अत्र स च प्रत्ययः स्त्री प्रत्ययः अप्रत्यय अर्धधातुरप्रत्ययः प्रातिपदिकम् इत्यत्र अप्रत्यय इत्यत्र प्रत्ययपदं स्त्री प्रत्ययं बोधयति तद्भिन्नमपि बोधयति, अतः एषा परिभाषा तत्र न प्रवर्तते इति सिद्धं। तदेव उक्तं मूले अस्याः प्रत्ययग्रहणे इत्यस्य अपवादत्वात् तदेकवाक्यतापन्नत्वाच्च अत्रापि ग्रहणपद संबंधेन स्त्री प्रत्यय सामान्यग्रहणे विशेषग्रहणे च प्रवृत्तिः न तु स्त्री प्रत्यय ग्रहणे ध्वनितञ्चेदम् अर्थवत्सूत्रे भाष्ये इति एवं अयम् अंशः मूले प्रतिपादितः। स्त्री प्रत्यये च उपसर्जनेन इति परिभाषा न ज्ञापकसिद्धा नापि न्यायमूला किन्तु वाचनिकी एव। शंगः संप्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रे वचनरूपेण पठिता इयं परिभाषा। तत्र स्थितिः सामान्यतः अस्माभिः द्रष्टुं शक्यते। तत्र पुत्रपतिशब्दान्ते उत्तरपदे परे शङन्तस्य संप्रसारणं स्यात् इत्यर्थं मनसि निधाय केनचित् एकदेशिना शङ्का कृता। कारीषगन्धी परमपुत्रः कारीषगन्ध्या परमपुत्रः कारीषगन्ध्या परमपतिः इत्यादौ अपि प्राप्नोति इति शङ्का कृता। तत्समाधानाय उत्तरपदवचनात् इति उक्तं। पुत्रपत्योः उत्तरपदयोः इति वक्तव्यम् इति उक्तम्। इत्युक्ते उत्तरपदयोः पुत्रपत्योः परयोः संप्रसारणम् इत्येव। तद् पुत्रपतिशब्दान्ते उत्तरपदे परे इति तेन पूर्वोक्तदोषो न भवति इत्युक्तम्। अनन्तरं तत्तर्हि वक्तव्यं न वक्तव्यम् इत्यादिना भाष्यकारेण तत् तादृशसमाधानं
परिहृत्य तत्र तत्पुरुषसमासस्य पूर्वोत्तरपदघटितत्वनियमात् तेन पूर्वपदम् उत्तरपदं च आक्षिप्यते तेन पुत्रपत्योः इति न उत्तरपदस्य विशेषणं तथा सति पुत्रपतिशब्दान्ते उत्तरपदे इति भवति तथा न किन्तु उत्तरपदे इत्येव पुत्रपत्योः विशेषणं तथा च उत्तरपदभूतयोः पुत्रपत्योः इति अर्थः सिद्ध्यति तदर्थम् उत्तरपदवचनं नावश्यकम् इति उक्तं तर्हि इहापि प्राप्नोति कारीषगन्धी पुत्रः कारीषगन्धीपतिः इत्यत्रापि इहापि तर्हि न प्राप्नोति किं संप्रसारणं न प्राप्नोति इति किं कारणं पूर्वपदम् इत्युच्यते न ह्यत्र श्यङ् पूर्वपदम् अस्ति श्यङन्तमेतत् पूर्वपदं तत्र पूर्वपदस्य श्यङः संप्रसारणं स्यात् इत्येव अर्थः वक्तव्यः उत्तरपदयोः पुत्रपत्योः इत्यत्र यथा कृतं तद्वद् अत्रापि श्यङः पूर्वपदस्य अथवा पूर्वपदभूतस्य श्यङः इति वक्तव्यं पूर्वपदभूतः श्यङ् कदापि न सम्भवति श्यङन्तमेव सम्भवति कथं प्रत्ययग्रहणे यस्मात् स तदादेर्ग्रहणं भवति एतत् परिभाषया तदादेः इत्युपस्थितत्वात् अत्र श्यङन्तं श्यङन्ततदाद्येव पूर्वपदं भवति श्यङ्रूपं न भवति इति उक्तं यदि प्रत्ययग्रहणे यस्मात् सः तदादेर्ग्रहणं भवति इत्युच्यते परमकारीषगन्धीपुत्रः परमकारीषगन्धीपतिः इति न सिद्ध्यति तत्र श्यङन्तस्य श्यङन्ततदादेः पूर्वपदत्वाभावात् अधिकं प्रविष्टं तत्र परमा इति शङ्कायां प्रत्ययग्रहणे यस्मात् स तदादेर्ग्रहणं भवति अस्त्रीप्रत्ययेन इति तत्र उक्तम् इत्युक्ते स्त्रीप्रत्ययेन तदादेर्ग्रहणं स्त्रीप्रत्ययेन तदादेर्ग्रहणं न भवति यत्र स्त्रीप्रत्ययः तत्र तदाद्यंशो न भवति तेन परमकारीषगन्धीपुत्रः इत्यादि सिद्ध्यति इति आशयः यदि अस्त्रीप्रत्ययेन इत्युच्यते अतिक्रान्तः कारीषगन्ध्याम् अतिकारीषगन्ध्यः तस्य पुत्रः अतिकारीषगन्ध्यपुत्रः अतिकारीषगन्ध्यपतिः इत्यत्रापि प्राप्नोति पूर्ववत् इत्युक्ते तदर्थम् उक्तम् अस्त्रीप्रत्ययेन अनुपसर्जनेन इति तत्र भाष्यकारैः परिष्कृतम् इत्युक्ते तस्य अर्थ एव स्त्रीप्रत्यये च अनुपसर्जनेन इति इदानीं परिभाषारूपेण यद् दृश्यते तत् अत्र अस्त्रीप्रत्ययेन अनुपसर्जनेन इति भाष्ये उक्तं तस्य अभिप्राय एव तथा च अनुपसर्जनेन स्त्रीप्रत्ययेन तदादेः ग्रहणं न भवति इत्यर्थः तेन किं परमकारीषगन्धीपुत्रः इत्यत्र तु अनुपसर्जनस्त्रीप्रत्ययः इति कृत्वा तत्र तदादेः ग्रहणं न भवति यो हि उपसर्जनं स्त्रीप्रत्ययो भवति एषा तत्र परिभाषा प्रत्ययग्रहणे यस्मात् स तदादेर्ग्रहणं भवति इति भवति इत्युक्ते स्त्रीप्रत्यये च अनुपसर्जनेन इति न भवति किन्तु प्रत्ययग्रहणे यस्मात् स विहितः इति परिभाषा तत्र प्रवर्तते तेन अतिकारीषगन्ध्यः पुत्रः इत्यत्र प्रत्ययान्त श्यङन्ततदादित्वाभावात् तत्र न भवति इत्येवं रूपेण समाधानम् उक्तं तत्र अस्याः परिभाषायाः निर्देशः केवलं किञ्चित् पदव्यत्यासेन एवं तत्र पठितः अस्ति तत्र ज्ञापकादिकं किमपि नोक्तम् अतः एषा परिभाषा श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रे वचनरूपेण पठिता न ज्ञापकसिद्धा नापि न्यायसिद्धा इति अस्माभिः ज्ञातव्यम् एवं अस्यां परिभाषायां परिभाषेन्दुशेखरे ये विषयाः निर्दिष्टाः ते संक्षेपतः अत्र प्रतिपादिताः अस्माभिः सम्यक् ज्ञाताः इति भावयन् एतावता अत्र उपसंहरामि। धन्यवादाः।